मम प्रियाः देशवासिनः, नमस्कारः। मन की बात कार्यक्रमे भवतां सर्वेषां स्वागतम् अभिनन्दनं च। मन की बात इति कार्यक्रमः देशस्य देशवासिनां च उपलब्धीनां समक्षं समानयनस्य दृढः मञ्चः अस्ति। देशेन साम्प्रतमेव एतादृशी एव उपलब्धिः दिल्ल्यां समायोजितायां ग्लोबल एआई इम्पैक्ट समिट नाम्नि सम्मेलने दृष्टा। एआई इम्पैक्ट समिट इत्यस्मिन् सम्मेलने नानादेशीयाः नेतारः, उद्योगजगतः प्रमुखाः, नवोन्मेषकारिणः, नवोद्यमक्षेत्रे संलग्नाश्च उद्यमिनः भारतमण्डपे एकत्रीभूताः। आगामिकाले कृत्रिमबुद्धिमत्तायाः शक्तेः उपयोगः जगति कथं भविष्यति इति दिग्दर्शनाय सम्मेलनमेतत् निर्णायकपरिवर्तनबिन्दुत्वेन सिद्धमभवत्। सखायः, अस्मिन् सम्मेलने विश्वनेतृभिः प्रौद्योगिकी क्षेत्रस्य प्रमुखकार्यपालकाधिकारिभिश्च सह मया मेलनस्य अपि अवसरः प्राप्तः। कृत्रिमबुद्धिमत्ता सम्मेलनस्य प्रदर्शनी विभागे मया विश्वनेतृभ्यः बहूनि वस्तूनि प्रदर्शितानि। अहं द्वौ विषयौ विशेषेण उल्लिखितुमिच्छामि। सम्मेलने उत्पादद्वयमिदं विश्वस्य नेतॄन् अत्यन्तं प्रभावितवत्। प्रथमः उत्पादः अमूल संस्थायाः प्रदर्शनी कक्षे आसीत्। तत्र निरूपितं यत् कृत्रिमबुद्धिः कथं पशुचिकित्सायाम् अस्माकं साहाय्यं करोति, अथ च कथं प्रतिसप्ताहं प्रतिचतुर्विंशतिहोरात्मक कृत्रिमबुद्धिसाहाय्येन कृषकाः स्वस्य दुग्धव्यवसायस्य, पशुपालनस्य च लेखाविवरणं व्यवस्थापयन्ति। सखायः, द्वितीयः उत्पादः अस्माकं संस्कृत्या सम्बद्धः आसीत्। विश्वस्य नेतारः एतद् दृष्ट्वा विस्मयं गताः यत् कृत्रिमबुद्धेः साहाय्येन वयं स्वकीयान् प्राचीनग्रन्थान्, प्राचीनज्ञानपरम्पराम्, अस्माकं च पाण्डुलिपिः कथं संरक्षामः, अथ च सर्वम् अद्यतनवंशानुक्रमानुरूपं कुर्मः। सखायः, प्रदर्शनीक्रमे प्रदर्शनार्थं सुश्रुतसंहितायाः चयनं कृतम्। आद्ये चरणे प्रदर्शितं यत् कथं प्रौद्योगिक्याः साहाय्येन वयं पाण्डुलिपीनां चित्रगुणवत्तां परिष्कृत्य ताः पठनयोग्याः कुर्मः। द्वितीये चरणे अस्य चित्रस्य यन्त्रपाठ्ये पाठे परिवर्तनं कृतम्। अग्रिमचरणे यन्त्रपाठ्यः पाठः कृत्रिमबुद्धिमत्तायाः अवतारेण पठितः। ततः परं प्रदर्शितं यत् कथं प्रौद्योगिक्या एतत् अमूल्यं भारतीयज्ञानं भारतीयभाषासु, वैदेशिकभाषासु च अनूदितुं शक्यते। भारतस्य प्राचीनज्ञानम् आधुनिक अवतारमाध्यमेन ज्ञातुं विश्वनेतारः महतीं रुचिं प्रदर्शितवन्तः। सखायः, अस्मिन् सम्मेलने जगतः कृत्रिमबुद्धिक्षेत्रे भारतस्य अद्भुतक्षमताः विश्वाय प्रदर्शिताः। अस्मिन् नवधौ भारतदेशेन त्रीणि भारतनिर्मितानि कृत्रिमबुद्धिप्रतिरूपाणि अर्पितानि। कृत्रिमबुद्धिसम्मेलनमिदं स्वभावतः अद्य पर्यन्तं सम्पन्नेषु सम्मेलनेषु बृहत्तमम् आसीत्। एतत् सम्मेलनमालक्ष्य युवजनेषु हर्षः, उत्साहश्च दर्शनीयः आसीत्। अहं सर्वेभ्यः देशवासिभ्यः अस्य सम्मेलनस्य सफलतायै वर्धापनानि समर्पयामि। सखायः, अहं प्रायः वदामि, यः क्रीडति सः विकसितो भवति। क्रीडा अस्मान् संयोजयति अपि। अद्यत्वे भवन्तः 2020 विश्वचषक क्रीडा स्पर्धाः पश्यन्तः भवेयुः। मम दृढः विश्वासः अस्ति यत् कदाचित् कञ्चित् विशिष्टं क्रीडकं प्रति दृष्टिः स्थिरा अपि जाता स्यात्। वेशभूषा तु कस्यचित् अन्यदेशस्य भवति, परं नाम श्रुत्वा अनुभूयते यत् अरे, एषः तु अस्माकं देशस्य इति। तदा हृदयस्य कस्मिंश्चित् कोणे मनाक् हर्षभावना उदेति, यतः सः क्रीडकः भारतीय मूल सम्भूतः भवति। तस्मै देशाय क्रीडति यत्र तस्य परिवारः निवसति। ते स्वस्वदेशस्य वस्त्रविशेषं धारयित्वा क्रीडाक्षेत्रे अवतरन्ति। पूर्णमनसा तस्य देशस्य प्रतिनिधित्वं कुर्वन्ति। केनडा देशस्य दले सर्वाधिकाः भारतीय मूल क्रीडकाः सन्ति। दलस्य नेतुः दिलप्रीत बाजवा इत्यस्य जन्म पंजाब राज्यस्य गुरदासपुरे अभवत्। नवनीत धालीवालस्य सम्बन्धः चण्डीगढ नगरेण अस्ति। अस्यां तालिकायां हर्ष ठाकर, श्रेयस मोवा सदृशानि बहूनि नामानि सन्ति, ये केनडा देशेन साकं भारतस्य अपि गौरवं वर्धयन्ति। अमेरिका दले कतिपयाः क्रीडकाः भारतीय गृहक्रीडाक्षेत्रात् निर्गताः सन्ति।
अमेरिकादलस्य नेता मोनाङ्क पटेलः पूर्वं गुजरातप्रदेशस्य 16 अष्टादशायुर्वर्गीये च दले अपि क्रीडितवान्। मुम्बईनगरस्य सौरभः, हरमीतसिंहः, दिल्ल्याः मिलिन्दकुमारः एते सर्वे अमेरिकादेशीयदलस्य गौरवाः सन्ति। ओमानदले अद्य समधिकाः क्रीडकाः सन्ति ये पूर्वं भारतस्य विविधराज्येषु क्रीडितवन्तः। जतिन्दर सिंहः, विनायक शुक्लः, करणः, जयः, आशीषः इत्यादयः क्रीडकाः ओमान क्रिकेट दलस्य दृढाः आधाराः सन्ति। न्यूजीलैंड, यूएई, इटली इत्यादीनां दलेष्वपि भारतीयमूलकाः क्रीडकाः स्वस्थानम् आरक्षन्ति। एतेषां बहूनां भारतीयमूलस्य क्रीडकानां प्रयासाः स्वदेशस्य गौरवं वर्धयन्ति, तत्रस्थानां युवानां कृते प्रेरणाः भवन्ति। इदमेव भारतीयतायाः वैशिष्ट्यम्। भारतीयाः यत्र कुत्रापि गच्छन्ति ते स्वमातृभूमेः मूलैः सम्बद्धाः एव तिष्ठन्ति, तथा च स्वस्य कर्मभूमेः अर्थात् यस्मिन् देशे निवसन्ति तस्य विकासे अपि सहयोगं कुर्वन्ति। मम प्रियाः देशवासिनः, काभ्यामपि पितृभ्यां स्वशिशोर्वियोगात् नान्यत् महद् दुःखमस्ति। बालशिशोः वियोगस्तु अति गम्भीरं दुःखं भवति। कानिचित् दिनानि पूर्वं वयं केरलप्रदेशस्य एकां लघ्वीं निष्पापाम् आलिन् शेरिन् एब्राहम् नाम्नीं बालिकां वियोजितवन्तः। केवलं 10 मासेषु एव सा अस्मात् लोकात् प्रयाता। कल्पयन्तु, तस्याः पुरतः सम्पूर्णं जीवनमासीत्, या सहसैव प्रयाता। कियन्तः एव स्वप्नाः आनन्दाश्च अपूर्णा एव सञ्जाता। तस्याः पितरौ यां पीडाम् अनुभवन्तः सा शब्दैः अवर्णनीया। किन्तु एतादृशे गम्भीरे दुःखेपि आलिनस्य पिता अरुण अब्राहम्, माता च शेरिन् इत्येताभ्याम् एतादृशः निर्णयः कृतः येन प्रत्येकं देशवासिनः हृदयं तयोः प्रति सम्मानभावेन परिपूर्णमभवत्। ताभ्याम् आलिनस्य अङ्गदानस्य निर्णयः कृतः। अस्मात् एकस्मात् निर्णयात् तयोः चिन्तनस्य महानता, व्यक्तित्वस्य विशालता च ज्ञायते। एकतः तौ स्वस्याः बालिकायाः वियोगशोकेन निमग्नौ आस्ताम्, अपरतः परोपकारभावः अपि तयोः अन्तःकरणे आसीत्। तौ इच्छतः यत् अन्यः कश्चित् परिवारः एतादृशं दिवसं मा पश्येत्। आलिन् शेरिन् अब्राहम् अद्य अस्माकं मध्ये नास्ति, किन्तु तस्याः नाम देशस्य अल्पवयस्कानाम् अङ्गदातॄणां नामावलौ समाविष्टं जातम्। सखायः, एतेषु दिनेषु भारतदेशे अङ्गदान विषये जागरूकत्वम् अनारतं वर्धते। अनेन तेषां जनानां साहाय्यं भवति येषां तस्य आवश्यकता अस्ति। अनेनैव साकं देशे चिकित्सकीय अनुसन्धानमपि बलं प्राप्नोति। अस्यां दिशि बह्व्यः संस्थाः, बहवः जनाश्च असाधारणं कार्यं कुर्वन्ति। सखायः, केरलप्रदेशस्य आलिन् इव बहवः जनाः सन्ति ये अङ्गदानमाध्यमेन अन्येभ्यः द्वितीयं जीवनं प्रदत्तवन्तः। यथा दिल्ली निवासिनी लक्ष्मीदेवी इति। सा गतवर्षे केदारनाथ यात्रां कृतवती। एतस्यै 14 किलोमीटर दीर्घा पर्वतीय यात्रा कर्तव्या आसीत्। एतत् ज्ञात्वा भवतां विस्मयः भविष्यति यत् सा एषां यात्रां हृदय प्रत्यारोपणानन्तरं कृतवती। तस्याः हृदयं प्रतिशतं केवलं 15 मितमेव कार्यं करोति स्म। एवं स्थिते सति तस्यै दातुः हृदयं प्राप्तं, यस्य मृत्युः जातासीत्। ततः परं तस्याः जीवनमेव परिवर्तितम्। पश्चिमबङ्गालप्रदेशस्य गौराङ्ग बनर्जी द्विवारं नाथुला स्थानं गतवान्। एतत् समुद्रतलात् 14,000 फीट् उपरि स्थितमस्ति। विशेषः अयं यत् सः एतां सिद्धिं फुफ्फुस प्रत्यारोपणानन्तरम् अलभत्। राजस्थान प्रदेशे सीकर निवासिनः रामदेव सिंहस्य वृक्क प्रत्यारोपणं कर्तव्यमासीत्। अद्य सः क्रीडाकार्यजातेषु उत्कृष्टं प्रदर्शनं करोति। सखायः, युष्माभिः एतादृशानि अनेकानि प्रेरकोदाहरणानि द्रष्टुं शक्यन्ते। अनेन पुनः इदं सिद्ध्यति यत् कस्यचिदेकस्य सत्प्रयासः न जाने कियत् जनानां जीवनं परिवर्तयितुं शक्नोति। अहं तान् सर्वान् जनान् हृदयेन प्रशंसामि यैः एतादृशानि सत्कर्माणि कृतानि। मम प्रियाः देशवासिनः, स्वतन्त्रतायाः अमृत महोत्सवावधौ मया रक्तदुर्गात् 5 प्राणानां विषये उक्तमासीत्। तेषु एकमस्ति दासतायाः मानसिकतायाः मुक्तिः।
अद्य देशः दासतायाः प्रतीकान् विहाय भारतीय संस्कृत्या सम्बद्धेभ्यः वस्तुभ्यः महत्त्वं ददाति। अस्यां दिशि अस्माकं राष्ट्रपति भवनेनापि एकं महत्त्वपूर्णं पदम् अंगीकृतम्। श्वः अर्थात फेब्रुवरी मासस्य 23 दिनाङ्के राष्ट्रपति भवने राजाजी उत्सवः समायोजयिष्यते। अस्मिन् अवसरे राष्ट्रपति भवनस्य केन्द्रीय प्राङ्गणे सी राजगोपालाचारी महोदयस्य प्रतिमायाः अनावरणं करिष्यते। असौ स्वतन्त्र भारतस्य प्रथमः भारतीय गवर्नर जनरल इति आसीत्। सः तेषु जनेषु आसीत् यैः सत्ता पदमिव न अपितु सेवारूपेण दृष्टा। सार्वजनिक जीवने तस्य आचरणम्, आत्मसंयमः, स्वतन्त्र चिन्तनं च अद्यापि अस्मान् प्रेरयन्ति। दौर्भाग्यात् स्वतन्त्रतायाः पश्चादपि राष्ट्रपति भवने आङ्ग्ल प्रशासकानां मूर्तयस्तु स्थापिताः आसन्, किन्तु देशस्य महद्भ्यः सुपुत्रेभ्यः स्थानं नैव दत्तम्। आङ्ग्लवास्तुकारस्य एडविन् लुटियन्स् इत्यस्य प्रतिमा अपि राष्ट्रपति भवने स्थापिता आसीत्। अधुना तस्य प्रतिमायाः स्थाने राजाजी महोदयस्य प्रतिमा स्थापयिष्यते। राजाजी उत्सवस्यावधौ राजगोपालाचारी महोदयमाधृत्य प्रदर्शनी अपि आयोजयिष्यते। एषा प्रदर्शनी फेब्रुवरी मासस्य 24 दिनाङ्कतः मार्च मासस्य च 1 दिनाङ्कपर्यन्तं प्रभविष्यति। अवसरं प्राप्य भवन्तः अपि एतां द्रष्टुम् अवश्यं गच्छन्तु। मम प्रियाः देशवासिनः, मन की बात इत्यस्मिन् कार्यक्रमे मया भवद्भिः साकं डिजिटल अरेस्ट इति आङ्किकी निग्रहण विषये विस्तरेण चर्चा कृता अस्ति। तदनन्तरं देशे आङ्किकी निग्रहणम्, आङ्किकी वञ्चनम् इत्यनयोर विषये अस्माकं समाजे प्रभूता जागरूकता सम्प्राप्ता। परमद्यापि अस्माकं परितः तादृशाः घटनाः भवन्ति याः अक्षम्याः सन्ति। निर्दोष जनाः आङ्किकी निग्रहणस्य आर्थिक वञ्चनायाश्च लक्ष्यं क्रियन्ते। अनेकवारं ज्ञायते यत् कस्यचित् वृद्ध नागरिकस्य आजीवनं सञ्चित धनं वञ्चितं। कदाचित् तस्य धनस्य अपहारः भवति यत् तेन बालानां शुल्कं दातुं सञ्चितमासीत्। व्यापारिभिः सह वञ्चनायाः वार्ताः अपि अस्माभिः श्रूयन्ते। कश्चित् दूरभाषं करोति, कथयति च अहम् एकः उच्चाधिकारी अस्मि, भवद्भिः कानिचित् विवरणानि दातव्यानि। तदनन्तरं सरलाः जनाः तथैव कुर्वन्ति। अतः युष्माकं सतर्कता, जागरूकता च अतीव आवश्यकी अस्ति। सखायः, भवन्तः सर्वे KYC अर्थात नो योर कस्टमर इति स्वग्राहकाभिज्ञान प्रक्रियां तु जानन्ति एव। यदा कदा भवद्भ्यः भवतां वित्तकोषात् KYC अद्यतनीकरणस्य अथवा पुनः स्वग्राहकाभिज्ञानस्य सन्देशाः आयान्ति, तदा मनसि प्रश्नः उत्पद्यते, मया तु पूर्वमेव KYC कृतमस्ति, तर्हि पुनः इदं किमर्थम्? भवद्भ्यः मम आग्रहः अस्ति, मा कुप्यन्तु। एतद् भवतां धनस्य सुरक्षायै एव अस्ति। वयं सर्वे जानीमः यत् अद्यत्वे निवृत्तिवेतनं, साहाय्यधनं, योगक्षेमधनं, UPI च सर्वं वित्तकोशेन सम्बद्धं भवति। एतस्मादेव कारणात् वित्तकोशाः समये समये पुनः स्वग्राहकाभिज्ञानं कुर्वन्ति, येन भवतां धनं सुरक्षितं भवेत्। आम्, अत्रापि भवद्भिः एकः विषयः ध्यातव्यः। ये अपराधिनः सन्ति ते कूटदूरभाषं कुर्वन्ति, SMS तथा च कूटसूत्रादिकं प्रेषयन्ति। अतः अस्माभिः सावहितं भवितव्यम्। एतादृशानां वञ्चकानां जाले च न पतितव्यम्। KYC अथवा पुनः KYC केवलं स्वस्य वित्तकोश शाखायां वा आधिकारिकतन्त्रमाध्यमेन तथा अधिकृतमाध्यमेन एव कारयन्तु। OTPE आधारसङ्ख्यां वा वित्तकोश सम्बन्धिनीं सूचनां कस्मैचिदपि मा यच्छन्तु। सर्वाधिका महत्वपूर्णा च वार्ता, स्वस्य पासवर्ड इति समये समये अवश्यं परिवर्तयन्तु। यथा प्रत्येकस्मिन् ऋतौ आहारादिकं परिवर्तते, वस्त्राणि अपि परिवर्तन्ते, तथैव नियमं कुर्वन्तु यत् कतिपयदिनेषु भवद्भिः स्वस्य पासवर्ड इत्यपि परिवर्तनीयम्। सखायः, साम्प्रतमेव भारतीय रिजर्व बैंक संस्थया एतेषु विषयेषु वित्तीय साक्षरता सप्ताहस्य आयोजनं कृतमासीत्। वित्तीय साक्षरतायाः इदमभियानम् इदानीं वर्षं यावत् चलिष्यति। अतः भारतीय रिजर्व बैंक संस्थायाः सन्देशं ध्यानेन शृण्वन्तु, स्वग्राहकाभिज्ञानं च अद्यतनं कारयन्तु। ध्यातव्यं, सम्यक् स्वग्राहकाभिज्ञानं समये च पुनः स्वग्राहकाभिज्ञानं करोति वित्तकोशं सुरक्षितम्।
भवन्तु सशक्त नागरिकाः, यतः सशक्त नागरिकैः एव निर्मीयते सुदृढम् आत्मनिर्भरं च भारतम्। मम प्रियाः देशवासिनः, अस्माकं कृषकाः केवलम् अन्नदातारः न सन्ति, ते भूमेः सत्यसाधकाः सन्ति। मृत्तिकायाः सुवर्णीकरणं किं भवति इत्यस्माकं कृषकेभ्यः एव शिक्षणीयम्। अद्यतनः अस्माकं कृषकः परम्परां तथा आधुनिक प्रौद्योगिकीम् उभे समं वहति। एतद् दृष्ट्वा मयि हर्षः जायते यत् अस्माकं कृषकाः अधुना केवलम् उत्पादनमेव न कुर्वन्ति, अपि तु गुणवत्तायाः मूल्यवर्धनस्य नूतन विपणिनां च अपि चिन्तनं कुर्वन्ति। ओडिशा राज्ये हिरोद पटेल नामकेन एकेन युव कृषकेन सम्बद्धा सूचना निस्सन्दिग्धम् अतीव प्रेरणादायिनी अस्ति। प्रायः 8 वर्ष पूर्वं यावत् सः स्वपित्रा शिवशंकर पटेल महोदयेन साकं पारम्परिकरीत्या धान्य कृषिं करोति स्म। परं तेन कृषिकार्यं नूतन दृष्ट्या द्रष्टुमारब्धम्। स्वकृषिक्षेत्रस्थ तडागस्य उपरि सुदृढं जालिकायुतं संरचनं निर्मितं। तस्य उपरि लतावर्गस्य शाकानि परिवर्धितानि। तडागस्य चतुर्षु दिक्षु कदली, अमृतफल, नारिकेल वृक्षाः रोपिताः। तडागे च मत्स्यपालनमपि आरब्धम्। मन्ये एकस्मिन्नेव स्थले परम्परागत कृषिरपि प्रवर्तते, शाकानि, फलानि, मत्स्यपालनं चापि। अनेन भूमेः उत्तमः उपयोगः अभवत्, जलस्य संरक्षणं जातम्, अतिरिक्त आयः अपि प्राप्तः। अद्य सुदूरात् कृषकाः तस्य आदर्श प्रारूपं द्रष्टुमागच्छन्ति। सखायः, केरल राज्यस्य त्रिशूर जनपदे एकः एतादृशः ग्रामोऽस्ति यत्र एकस्मिन्नेव कृषिक्षेत्रे 70+ प्रकारकाणि धान्यशस्यानि रोप्यन्ते। तेषु स्थानीय प्रकारकाणि अपि सन्ति, औषधीय प्रकारकाणि अपि सन्ति, अन्य राज्येभ्यश्च आनीताः प्रजातयः अपि सन्ति। न केवलम् इदं कृषिकार्यमेव, अपि तु बीजानां रिक्थरक्षणस्यापि महत् अभियानमस्ति। अस्माकं कृषकाणां परिश्रमस्य प्रभावः अङ्काकलनेऽपि दृश्यते। भारतदेशः अद्य विश्वस्य महान् व्रीहि उत्पादक देशः सञ्जातः अस्ति। 15 कोटि टनाधिक परिमितं तण्डुलोत्पादनं न खलु एषा न्यूनोपलब्धिः। वयं स्वकीयाः आवश्यकताः पूरयामः। विश्वस्य फूड बास्केट इति खाद्यान्नपुटकाय अपि योगदानं कुर्मः। सखायः, अधुना तु कृष्युत्पादाः वायुमार्गेणापि सुलभतया विदेशं प्रेष्यन्ते। कर्णाटक राज्यस्य नञ्जनगुड कदली फलानि, मैसूरु ताम्बूलपत्राणि, इण्डी जम्बीराणि च मालदीव देशं प्रेषितानि। एते उत्पादाः स्वस्य स्वाद गुणवत्ताभ्यां प्रसिद्धाः सन्ति। एतेभ्यः GI टैग अपि प्रदत्तमस्ति। अद्यतनाः कृषकाः गुणवत्ताम् इच्छन्ति, परिमाणं वर्धयन्ति, स्वकीयां च अभिज्ञानं निर्मान्ति। मम प्रियाः देशवासिनः, गतवर्षे अस्मिन्नेव काले सम्पन्नस्य महाकुम्भस्य अद्भुतानि चित्राणि भवद्भिः अवश्यं स्मर्यन्ते। संगमतीरे जनसागरस्य उद्गमः, आस्थायाः अगाधः प्रवाहः, स्नानस्य तस्मिन् पवित्रे क्षणे मन्ये भारतदेशः आत्मनः सनातन चेतनायाः साक्षात्कारं कुर्वन्नासीत्। सखायः, महाकुम्भस्य सा एव धारा, स एव माघमासः, सा एव श्रद्धायाः स्वरः। यदा उत्तरदिशातः दक्षिणदिशि गच्छति तदा एकं नूतनमभिज्ञानं गृह्णाति। सखायः, केरलभूमौ भारतपुझा नद्याः तीरे तिरुनावायायाम् 1 शताब्दपुरातनी परम्परास्ति, मामङ्गम् इति। अनेके जनाः तं महामाघ महोत्सवः अथवा केरलकुम्भः इत्यपि कथयन्ति। माघमासे पवित्र नद्यां स्नानं तत्क्षणं च जीवनस्य स्थायि स्मरणम्, एषा एव अस्य आत्मा अस्ति। कालप्रवाहे एषा परम्परा मन्ये विलुप्ता एव आसीत्। प्रायः 50-200 वर्षपर्यन्तम् आयोजनमिदं न तादृक् भव्यमासीत् यथा पूर्वं भव्यमासीत्। परमधुना स्वरिक्थं पुनः अभिजानति। अस्माकं राष्ट्रे इतिहासः पुनः परिवर्तितः। वारेस्मिन् विना कयाचिदपि विशेष घोषणया केरलकुम्भस्य सफलमायोजनमभवत्। जनाः परस्परं सूचितवन्तः, कर्णपरम्परया वार्ताः प्रसृताः, पश्यन्तः एव श्रद्धालवः तिरुनावायां समागताः। सखायः, महाकुम्भः वा केरलकुम्भो वा एतानि केवलं स्नानपर्वाणि एव न सन्ति,
अपितु स्मृतेः जागरणमिदम् संस्कृतेः पुनः स्मरणमिदम् उत्तरदिग्भागतः दक्षिणं यावत् नद्यः भिन्नाः स्युः तीराणि भिन्नानि स्युः परम् आस्थायाः धारा एका एव अयमेव भारतदेशः। सखायः अस्माकं देशे ते जनाः सदा जनानां हृदयेषु वसन्ति ये समाज कल्याणाय कार्यं कुर्वन्ति ये स्वेषु सत्कर्मसु जनतायै एव प्राथमिकतां दत्तवन्तः। अम्मा जयललिता महोदया एतादृशी एव लोकप्रिया नेत्री आसीत्। फेब्रुवरी मासस्य 24तमे दिने तस्याः जन्मदिवसस्य अवसरः भवति। तमिलनाडु जनानां तां प्रति स्नेहः इयान् प्रगाढः आसीत् यः अद्यापि मया राज्ययात्रायां दृश्यते। अम्मा जयललिता महोदयायाः नामस्मरणमात्रेणैव तमिलनाडु निवासिनां मुखानि प्रसन्नानि भवन्ति। अस्माकं नारी शक्तेः तया सह विशेषः सम्बन्धः आसीत्। एतदपि एतदर्थमस्ति यतो हि प्रशासति सति तया मातृभ्यः भगिनीभ्यः पुत्रीभ्यश्च अनेके प्रशंसनीयाः प्रयत्नाः कृताः। राज्ये विधिव्यवस्थां सुदृढां कर्तुमपि तया सुदृढाः पादक्षेपाः कृताः। देशभक्तिः तस्याः अन्तःकरणे पूर्णतया व्याप्ता आसीत्। अनेन साकमेव भारतस्य सांस्कृतिक रिक्थे तस्याः महान् गौरवः आसीत्। अम्मा जयललिता महोदयया समं सञ्जातानि सर्वाणि मेलनानि संवादाः अद्यापि मम मनसि प्रत्यग्राणि सन्ति। सा गुजरात राज्ये 12,2000 च मम शपथग्रहण समारोहेऽपि सम्मिलिता आसीत्। यदा आवां स्वस्वराज्ययोः मुख्यमन्त्रिणौ आस्व तदा सुशासन प्रभृतिषु विषयेषु अस्माकं मध्ये प्रायः संवादः भवति स्म। तस्याः चिन्तनम् अतीव स्पष्टं, विचाराश्च अतीव सुव्यवस्थिताः आसन्। एषा तस्याः महती विशेषता आसीत्। केभ्यश्चित् वर्षेभ्यः पूर्वं पावने पोङ्गल पर्वणि तया अहं मध्याह्न भोजनाय चेन्नई नगरे आमन्त्रितः। तस्याः स्नेहसिक्तः भावः मम कृते अविस्मरणीयः भविष्यति। पुनरपि तस्यै विनम्रां श्रद्धाञ्जलिं समर्पयामि। समाजाय तया कृताः सेवाः सर्वदा स्मृतौ भविष्यन्ति। मम प्रियाः देशवासिनः, अधुना अहं संवादं करिष्यामि मम प्रियैः लघुभिः प्रज्ञावन्तैः बालकैः सह येषां परीक्षा प्रवर्तते। आशासे यत् अस्य मासस्य आदौ भवन्तः परीक्षा पे चर्चा इति कार्यक्रमं दृष्टवन्तः स्युः। काञ्चित् शिक्षां च प्राप्तवन्तः स्युः। किन्तु पुनरपि पृच्छामि यत् आपीडनं तु नैव गृह्णन्ति। मम प्रियाः बालकाः, भवन्तः खलु परीक्षा योद्धारः। अयं मे विश्वासः यत् नूनं भवन्तः मनसा परीक्षा प्रस्तुतये सन्नद्धाः स्युः। आम्, एतस्मिन् काले मनसि कश्चित् संशयः स्वाभाविकः। कदाचित् प्रतीयते यत् स्मरणे सर्वं स्थास्यति न वा। कदाचित् प्रतीयते यत् समयः अल्पो न भवेत्। एते भावाः प्रत्येकं वंशानुक्रमस्य बालैः सर्वैः अनुभूताः। न खलु भवन्तः एकाकिनः। स्मर्तव्यं यत् भवतां मूल्यं केवलम् अंकपत्रेण न निर्धार्यते। अतः आत्मविश्वासं धारयन्तु। यदधीतं तत् पूर्ण मनोयोगेन लिखन्तु। यन्न ज्ञातं तेन एकेन प्रश्नेन मनः न आक्रान्तं भवतु। एकः अन्यः सन्देशः, पितृभ्याम् आचार्येभ्यश्च सततं संवादं कुर्युः। ते भवतां परिश्रमेण एव तुष्टाः भवन्ति, न खलु अंकैः। भवतां प्रयासेनैव भवताम् अभिज्ञानं कुर्वन्ति। मम पूर्णः विश्वासः अस्ति यत् भवन्तः परीक्षायामपि सफलाः भविष्यन्ति। जीवनस्य सर्वोच्च शिखरानपि प्राप्स्यन्ति। सखायः, इदानीं रमजान मासः प्रवर्तते। अहमस्य पवित्र मासस्य कृते सर्वेभ्यः शुभकामनाः वितरामि। शीघ्रमेव होली पर्व अपि आगमिष्यति। मन्ये रंग हर्ष हास्य पूर्णः कालः आगन्ता इति। भवन्तः सर्वे परिवारैः सह उत्सवान् आनन्देन आचरन्तु। वोकल फॉर लोकल इति मन्त्रः अपि स्मर्तव्यः। अस्माकं होलिका पर्वणि अन्येषु चोत्सवेषु नैके सज्जायोग्य सम्भाराः प्रविष्टाः ये विदेशी उत्पादाः सन्ति। एते उत्सवेभ्यः दूरीकरणीयाः। होलिका पर्वणः अपि दूरीकरणीयाः। स्वदेशी स्वीकुर्वन्तु। यदा भवन्तः स्वदेशी वस्तूनि क्रीणन्ति तदा राष्ट्रस्य आत्मनिर्भरता अभियाने अपि साहाय्यं भविष्यति। सखायः,
प्रतिमासं मन की बात कार्यक्रमाय भवद्भ्यः अनेके परामर्शाः प्राप्यन्ते। भवतां सन्देशैः देशस्य प्रत्येकं कोणे स्थितानाम् अद्भुत प्रतिभानां विषये ज्ञानं भवति। स्वार्थं परित्यज्य समाजाय किञ्चित् कर्तुं प्रेरणादायक गाथाः भवता अशेष देशवासिभ्यः प्राप्ताः। भवन्तः एतादृशान् प्रयत्नान् अविरतं कुर्वन्तु। भवतां सन्देशानां प्रतीक्षा भविष्यति। पुनरपि भवद्भ्यः भवतां च परिवारेभ्यः आगामि उत्सवानां हार्दाः शुभकामनाः। बहुशः धन्यवादाः। नमस्कारः।